ब्रह्म ॐ भूर्भुवः स्वः नमस्ते रुद्रमन्यबहुतो दैषवे नमः बाहुव्यामुतते नमः जाते रुद्रशिवा तनोरघूरा पापकाशिनी शयानस्तन्वासन्तमया गिरिसन्ताभिजागसे जामगुं गिरिसन्तास्ते शिवाङ्गिरितताङ्गुरुमाहि गौसे पुरुषं जगता शिवेन वदसात्वा गिरिजा च पदामसि जथा सर्वमि जगदक्ष्मगुं सुमना असद अद्यवोदधिवक्ता प्रथमो देव्योऽभिगगायोश्च सर्वाञ्जं भयं सर्वाश्च जातुधान्योधराजी पराशुभा असोस्ताम्रो अरुणोदमुग्रो सुमङ्गलः जय जय रुद्रा अभिधो दिक्श्रिता सासुतो वै गागुमेडयेमहे असोजो भद्रपतिनीलग्रीवो विलोहितः उदयनाङ्गो वा अदृश्रन्नदृशन्नुदहाभ्यः सदृष्टो मृडयातिना नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेढुगे अथो ज्येष्ठद्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धर्मस्तमभयोरात्निवर्यम् जास्तते हस्तैकवः परादा भगवो बपा विजन्धनो कपर्दिनो विशल्य बाणमाहुताने सन्नसदैकवापरश्रीगङ्गदे जाते धर्मे दुष्टमास्ते बभूवते धनुः तयास्मान् विश्वदीक्षमय स्मया परिभुजा।